वेल्कम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते हार्दं स्वागतं व्याहरामः। मम नाम जे रामकृष्णः इति तिरुपतिस्य राष्ट्रीयसंस्कृतविद्यापीठस्य व्याकरणविभागे आचार्योऽस्मि। सम्प्रति वैयाकरणसिद्धान्तलघुमञ्जूषां समाश्रित्य प्रवृत्ते पञ्चदशे पत्रे पंचम विभक्त्यर्थविचारः यः वर्तते तत्र अन्तिमः पाठः प्रतिनिधि प्रतिदाने च यस्मात् इत्यारभ्य दूरान्तिकार्थेभ्यो द्वितीया च इति सूत्रं यावत् अयं पाठः प्रचलिष्यति। अस्य पाठस्य मुख्याः अंशाः सन्ति यथा प्रस्तावना, उपोद्घातः, प्रतिनिधि प्रतिदाने च यस्मात् इत्यादीनां षण्णां सूत्राणां लघुव्याख्यानम्। एतेषामेव षण्णां सूत्राणां लघुमञ्जूषारीत्या विचारः। अन्ते अस्य पाठस्य सारः इति। आदौ प्रस्तावनारूपेण किञ्चिदुच्यते। अतीते पाठे नाम पंचमी विभक्त्यर्थसम्बद्धतया चतुर्दशे पाठे अतीते बहिर्योगे पंचमे सिद्धिप्रकारः पंचम्यपाङ् परिभिः इति सूत्रस्य लघुव्याख्यानं लघुमञ्जूषारीत्या तदर्थविचारः। आङ् मर्यादावचने इति सूत्रे वचनशब्देन अभिविधेरपि ग्रहणं, मर्यादायाः कालदेशभेदेन द्वैविध्यं तथा अभिविधेरपि कालदेशभेदेन द्वैविध्यम् इत्येवमादयः अंशाः अतीते पाठे विचारिताः। सम्प्रति अद्यतनपाठस्य उपोद्घातत्वरूपेण किञ्चिदुच्यते। प्रतिनिधिप्रतिदाने च यस्मात् अकर्तर्युरणे पंचमी विभाषा गुणे स्त्रियां पृथग्विना नानाभिस्तृतीयान्यतरस्यां कर्णे च स्तोकाल्पकृच्छ्रकतिपयस्या सत्त्ववचनस्य दूरान्तिकार्थेभ्यो द्वितीया च इति पंचमी विभक्तिविधायकानि षट् सूत्राणि सन्ति। एतेषां सूत्राणाम् अर्थः विचार्यते। आदौ आद्यं सूत्रं प्रतिनिधि प्रतिदाने च यस्मात् इति तस्य सूत्रस्य लघुव्याख्यानम्। अष्टाध्याय्यां द्वितीयाध्यायस्य तृतीये पादे एकादशं सूत्रं प्रतिनिधि प्रतिदाने च यस्मात् इति। अत्र कर्मप्रवचनीयुक्ते इति सूत्रात् कर्मप्रवचनीयुक्ते इति पदमनुवर्तते। पंचम्यपाङ् परिभिः इति सूत्रात् पंचमी इति च पदमनुवर्तते। प्रतिनिधि प्रतिदाने च यस्मात् इति पदविभागः त्रिपदं सूत्रमिदम्। प्रतिनिधिश्च प्रतिदानञ्च प्रतिनिधि प्रतिदाने इति द्वन्द्वसमासः। प्रतिनिधिर्नाम किम् चेत् मुख्यस्य अभावे तत्सदृशः यत्र उपादीयते स एव प्रतिनिधिः। अतएव प्रतिनिधीयते सदृशीक्रियते असौ इत्यर्थे प्रतिनि इत्युपसर्गद्वयपूर्वकात् धारणपोषणयोः इति धातोः उपसर्गे घोः कीति सूत्रेण कर्मणि कि प्रत्यये अयं प्रतिनिधिशब्दः सिद्ध्यति। अत्र प्रक्रियायां कोऽपि क्लेशः नास्ति। प्रतिनिधा इति नाम प्रतिनीत्युपसर्गपूर्वक धा धातु उपसर्गे घोः किः कि प्रत्ययः ककारस्य सम्बन्धलोपे आतो लोपे सूत्रेण आकारस्य लोपे प्रतिनिधि प्रतिनिधि इति शब्दः सिद्ध्यति। नाम सदृशीक्रियते असौ इत्यर्थः। प्रतिनिधि शब्दस्य रघुवंशे प्रयोगः दृश्यते यथा
సుతాం తదీయాం సురభేః కృత్వా ప్రతినిధిం శుచిః ఆరాధయ సపత్నీకః ప్రీత కామదుఘాహి సా. అత్ర ప్రతినిధి శబ్దः ప్రయుక్తः. నామ సుతాం తదీయాం సురభేః, సురభేః తదీయామేవ సుతాం ప్రతినిధిం కృత్వా శుచిర్భూత్వా సపత్నీకః త్వం తాం సుతాం ఆరాధయ తేన ప్రీతా సా సురభేః సుతా కామదుఘా భవతి. నామ సర్వాన్ కామాన్ దోగ్ధి ఇత్యర్థః. అత్ర వస్తుతః సురభేః పూజా కర్తవ్య, కింటు సురభిః యదా న లభ్యతే తత్ ప్రతినిధిత్వేన తదీయా సుతా స్వీకృతా. అస్మిన్ అర్థే ప్రతినిధి శబ్దः రఘువంశే ప్రయుక్తः. ప్రతిదానం నామ దత్తస్య ప్రతినిర్యాతనం నామ తుల్యమూల్యకం ప్రత్యర్పణం. అత్ర ప్రతి ఉపసర్గపూర్వక డుదాయి దానే ఇత్యస్మాత్ ధాతోః భావే లిట్ ప్రత్యయ కృతే ప్రతిదా లిట్ లకారట కరణబంధలోపి యోరణకు అనాదేశే సవర్ణదీర్ఘే చ ప్రతిదానం నమ ప్రతిదానం తదర్పణం ఇత్యమరః. ఏవంచ యతః ప్రతినిధిః యతః ప్రతిదానం చ తత్ర కర్మ ప్రవచనీయుక్తే పంచమీ ఇత్యర్థః. ఉదాహరణం ప్రద్యుమ్నః కృష్ణాత్ ప్రతి. నామ ప్రతినిధేః ఇదముదాహరణం. కృష్ణశబ్దాత్ పంచమీ విభక్తిః ప్రవృత్తం. ఏవం తిలేభ్యః ప్రతియచ్చతి మాషాన్. తిలశబ్దాత్ పంచమీ విభక్తిః ప్రతిదానం ఇత్యర్థే. అత్ర ప్రతినిధి ప్రతిదానయోః ఇది సూత్రం. నామ ప్రతినిధిః ఇత్యస్మిన్ అర్థే ప్రతిదానం ఇత్యస్మిన్శ్చ అర్థే ప్రతి ఇది శబ్దస్య కర్మప్రవచనీయ సంజ్ఞా అస్తి ఇతి తదర్థః. యదా కర్మప్రవచనీయ సంజ్ఞా వర్తతే ప్రకృతసూత్రేణ ప్రతినిధి ప్రతిదానే చ యస్మాదితి సూత్రేణ పంచమ్యాం ప్రద్యుమ్నః కృష్ణాత్ ప్రతి ఇతి. నామ శ్రీకృష్ణः యథా తత్తద్విషయే ప్రసిద్ధः తత్సదృశः ప్రద్యుమ్నోపి ఇత్యర్థः. ప్రద్యుమ్నో నామ వాసుదేవస్య అర్థः శ్రీకృష్ణస్య పుత్రः అయం. ఏవం తిలేభ్యః ప్రతియచ్చతి మాషాన్ ఇత్యత్ర ఏ పూర్వం గృహీతాః తిలాః తేభ్యః మాషాః ప్రతిదానం ప్రత్యర్పణం ఇత్యుక్తం. నామ తుల్యమూల్యకం ప్రత్యర్పణం స ఏవ అర్థः అత్ర. ఏతావత్పర్యంతం స్థూలతః సూత్రార్థः వర్ణితः. సంప్రతి లఘుమంజూషారీత్యా సూత్రార్థः విచార్యతే. ప్రద్యుమ్నః కృష్ణాత్ ప్రతి సదృశः ప్రత్యర్థः కృష్ణసదృశः ఇతి బోధः. తిలేభ్యః ప్రతియచ్చతి మాషాన్. అత్ర గ్రహణపూర్వకం ప్రత్యర్పణం ప్రతి సమభివ్యాహృత యచ్చతేరర్థः. తిలగ్రహణపూర్వకం ఆశ ప్రతిదానం ఇది బోధः. సంప్రతి లఘుమంజూషా పంక్తీనాం అర్థः వివరీయతే. ప్రతినిధౌ ప్రద్యుమ్నః కృష్ణాత్ ప్రతి ఇత్యుదాహరణం సిద్ధార్థకౌముద్యాభ్యుక్తం నాగేశోపాధ్యాయేన విధమే ఉచ్యతే. అత్ర ప్రద్యుమ్నః इति शब्दस्य विषये किञ्चित् उच्यते. द्युम्नं वित्ते बलेऽपि च इति मेदिनी. नाम वित्तम् इत्यस्मिन् अर्थे बलम् इत्यस्मिन्स्य अर्थे द्युम्नशब्दः प्रयुज्यते. प्रकृष्टं द्युम्नं यस्य सः प्रद्युम्नः. प्रकृते बलम इत्येवर्थं स्वीकुर्मः. बलं नाम शक्तिः. नाम श्रीकृष्णस्य यावती शक्तिः तत्
सदृशी शक्तिः अत्रापि। मदनो मन्मथो मारः प्रद्युम्नो मीनकेतनः इत्यमरः। प्रद्युम्नः इत्युक्ते एवं रीत्या विग्रहः वक्तव्यः। कथं द्युम्नं वित्ते बलेऽपि च इति कोशानुसारेण द्युम्नशब्दः बलार्थकः इति। प्रकृष्टं द्युम्नं बलं यस्य सः प्रद्युम्नः स च मन्मथः। वासुदेवस्य पुत्रोऽयं। प्रति नाम प्रतिनिधिः सदृशः। अत्र प्रसंगात् किञ्चित् वच्मि। अमरसिंहस्तु पापीयान् पाणिनीयमचोचरत् इति मया कल्पितः अयं पाठः। प्राचीनरीत्या पाठः अस्ति अमरसिंहस्तु पापीयान् सर्वं भाष्यमचोचरतु इति। किन्तु महाभाष्यस्य प्रभावः तथा न दृश्यते। किन्तु पाणिनीयम् इति उच्यते चेत् पाणिनेः प्रभावः अस्ति, वार्तिककारस्य प्रभावः अस्ति, क्वचित् भाष्यकारस्यापि। प्रकृते अत्रैव पश्यन्तु, सूत्रम् अस्माभिः कथम् इदानीं पठितं, प्रतिनिधिप्रतिदाने च यस्मात् इति। ततः पूर्वं प्रति इत्यस्य कर्मप्रवचने संज्ञा कथमुक्ता इत्युक्ते प्रतिः प्रतिनिधिप्रतिदानयोः। एवमेव लक्षणेत्थं भूताख्यानभागवीप्सासु प्रतिपर्यनवः इति सूत्रेणापि प्रतिशब्दस्य कर्मप्रवचने संज्ञा उक्ता लक्षणायां वीप्सायां च अर्थे। इदानीम् एतत् सूत्रद्वयं किञ्चित् पार्श्वे स्वीकुर्मः। किं सूत्रद्वयं? प्रतिः प्रतिनिधिप्रतिदानयोः इति सूत्रम्, एवं लक्षणेत्थं भूताख्यानभागवीप्सासु प्रतिपर्यनवः इति सूत्रम्। उभयत्रापि सूत्रे प्रतिशब्दः अस्ति। उभयत्रापि कथं कस्मिन् अर्थे कर्मप्रवचने संज्ञा इत्युक्ते आद्ये सूत्रे प्रतिदित्यस्मिन् अर्थे, एवं लक्षणेत्थं भूताख्यान सूत्रे तु लक्षणा इत्थं भूताख्यानं भागः वीप्सा इत्याद्यर्थे च इति प्रतिशब्दस्य अनेन सूत्रद्वयेन कर्मप्रवचने संज्ञा उक्ता। इदानीम् एतत् सूत्रद्वयस्य आनुपूर्व्यं सुष्ठु पश्यन्तु। अमरकोशस्यापि पङ्क्तिं पश्यन्तु। अमरकोशपङ्क्तौ पाणिनीप्रभावः सुष्ठु दृश्यते। कथं? प्रतिप्रतिनिधौ वीप्सा लक्षणादौ प्रयोगतः इति। तत्तत् प्रयोगतः प्रयोगानुसारात् प्रति इति शब्दः प्रतिनिधिः इत्यस्मिन् अर्थते, वीप्सा इत्यस्मिन् अर्थे वर्तते, लक्षण इत्यस्मिन् अर्थे वर्तते, इत्थं भूताख्यानम् इत्येवं रीत्या अर्थे वर्तते इति। नाम महात्मना अमरसिंहेन सुष्ठु पाणिनीयम् अधीतम् इत्यत्र एतादृशवाक्यानि नैकशः सन्ति। अत एव नामलिङ्गानुशासने पाणिनीयप्रभावः इति नाम्ना मया कश्चन ग्रन्थोऽपि तत्र लिखितः वर्तते। भवतु आस्तां तावत्। प्रतिदानम् इत्यत्र उदाहरणं भवति तिलेभ्यः प्रतियच्छति माशान् इति। अत्र प्रतियच्छति इत्यत्र प्रति इत्युपसर्गपूर्वकात् दाण् दाने इति धातोः वर्तमाने लटि तिप्रते कर्तरिष्यपि पाघ्राद्भास्तां ना दाण् दृश्यर्ति सर्तिशत सदां पिबजिघ्रधमदिष्ठमनयच्च पश्यर्धधौषय्य सीदाः इति। अत्र दाण् धातोः स्थाने यच्छादेशे सति प्रतियच्छति इति रूपं सिद्ध्यते। तिङन्तप्रक्रिया प्रतियच्छति। तिलेभ्यः प्रतियच्छति माशान् इत्युक्ते अत्र परस्परम् उपकारः दृश्यते। कथं? देवदत्तः प्रथमं तिलान् ददाति, यज्ञदत्तः तत्परिमितान् माशान् देवदत्ताय प्रतिददाति इत्युक्ते
అన్యోన్యం పరస్పరం అత్ర ఉపకృతి ప్రతీయతే. ఏతావత ప్రతినిప్రతాదిస్మాత్ సూత్రార్థ సంపూర్ణ. ద్వితీయం సూత్రం అకర్తర్యురణే పంచమే తస్య ఆదౌ లఘు వ్యాఖ్యాన క్రియతే. అష్టాధ్యాయాం ద్వితీయాధ్యాయస్య తృతీయ పాదే చతుర్వింశతితమమిదం సూత్రం. అకర్తరి రుణే పంచమీ ఇది పదవిభాగः త్రిపదం సూత్రమిదం. హేతౌ ఇత్యనవర్తతే. కర్తృవర్జితం యదృణం హేతుః తతః పంచమీ. हेतुतृतीयायाः नाम हेतौ इति सूत्रेण तृतीया प्राप्त तस्याः अपवादः अयं विधिः. उदाहरणं शतात् बद्धः. अत्र शतात् इत्यत्र या पञ्चमी प्रकृतसूत्रेण सा विहिता. नाम शतहेतुकबन्धनकर्म. नाम देवदत्तः बद्धः, बन्धनक्रियायां देवदत्तः कर्म. केन हेतुना सह बद्धः इत्युक्ते शतं रूप्यकाणि तेन देयानि आसन् कदाचित् न दत्तानि इति हेतोः शतहेतुकबन्धनकर्म अयम्. अकर्तरि इति कथनेन शतेन बन्धितः इत्यत्र न पञ्चमी. अत्र कथम् इत्युक्ते बद्धः बन्धितः उभयत्रापि बन्धधातुरेव, उभयत्रापि क्तप्रत्ययः एव. किन्तु बद्धा इत्यत्र शुद्धधातोः क्तप्रत्ययः, बन्धितः इत्यत्र तु निजन्ताधातोः क्तप्रत्ययः. उत्तमर्णाय देयत्वात् शतं ऋणं भवति. अत्र तत्प्रयोजको हेतुश्च इति सूत्रे च शब्देन कर्तृसंज्ञापि. एतावत् किं जातम्, अत्र शतं कर्ता भवति, अतः कर्तृर्थे न पंचमी. किन्तु यतोहि सूत्रं कथं वर्तते, अकर्तरि. पूर्वं शताद्बद्धः इत्यत्र शतं न कर्तृसंज्ञकं किन्तु हेतुसंज्ञकम्. अतः हेतौ गम्ये पंचमे. अत्र तु शतेन बन्धितः इत्यत्र यः शतशब्दः अयं तु कर्तृवाचके हेतोः अत्र पंचमे नास्ति, किन्तु हेतौ तृतीया. इदानीं लघुमञ्जूषायाम् एतद्विषये किञ्चिदेव उक्तं. यथा शताद् बद्धः हेतुमद्भावः पञ्चम्यर्थः शतहेतुकबन्धनकर्म इति बोधः. कर्तृसंज्ञारहितं हेतुभूतं च यदृणं तद्वाचकात् पंचमी इत्यर्थः. हेतुमद्भावः पञ्चम्यर्थः. बद्धः इत्यत्र कर्मणिक्तः पूर्वमे उक्तं. नाम चैत्रेण मैत्रः शताद् बद्धः इति पूर्णं वाक्यं. शताद् बद्धः कः, मैत्रः. कुतः, नाम केन इत्युक्ते चैत्रेण. पूर्वमुक्तं शतं रूप्यकाणि चैत्राय देयानि आसन् न दत्तानि इति. शतेन चैत्रेण मैत्रो बन्धितः इत्यत्र शतशब्दात् पंचमे वारणाय अकर्तरि इत्युक्तं. चैत्रः प्रयोज्यकर्ता, तत्प्रयोजकहेतुश्चेति शतस्य कर्तृत्वम्. अनन्तरं तृतीयं सूत्रं विभाषा गुणे स्त्रियाम्. अस्य लघुव्याख्यानम्. अष्टाध्याय्यां द्वितीयाध्यायस्य तृतीये पादे पञ्चविंशतितमम् अत्र हेतौ इति सूत्रम् अनुवर्तते. हेतौ तस्य विशेषणं गुणे, न स्त्री अस्त्री तस्याम्. एवम् अत्र अकर्तर्युणे पंचमी इति सूत्रात् पंचमी इति पदं वर्तते. इदानीम् अस्त्रियाम् इत्यत्र न स्त्री अस्त्री तस्याम् अस्त्रियाम् इति नैतत्पुरुषः. गुणे हेतौ स्त्रीलिङ्गभिन्ने पंचमी वा स्यात् इत्यर्थः. पंचम्याः अभावे हेतौ तृतीया. यथा जाड्यात् जाड्येन वा बद्धः विभाषा इत्युक्तम्. अतः अत्र किं भवति, विकल्पेन इदं भवति. पंचम्याः अभावे हेतौ सूत्रं तृतीया. यथा जाड्यात् बद्धः जाड्येन बद्धः, नाम जाड्यहेतुकबन्धनकर्म चैत्रादिः. अत्र अमरकोशे सुधाव्याख्यायाम्
ఇష్టం వా అనిష్టం వా సుఖం దుఃఖం వా నవేత్తి యో మోహాత్ పరవశగో భవేదిహ జడ సంజ్ఞక పురుషః. జడో నామ కః జాడ్యాద్ బద్ధః జాడ్యేన బద్ధః ఇత్యుక్తం. జడస్య కర్మ అథవా జడస్య భావః జాడ్యం సత్యం. జడో నామ కః ఇది చేత్ సుధా వ్యాఖ్యాయం ఉక్తం. అమరకోశస్య సుధా వ్యాఖ్యాయం. ఇష్టం వా అనిష్టం వా సుఖం వా దుఃఖం వా యః న వేత్తి మోహాత్ పరవశగః. కిమర్థం సహ న వేత్తి ఇత్యుక్తే మోహాత్ పరవశగః అస్తి స ఏవ జడః ఇత్యుచ్యతే. ఏం స్థితే మనుస్మృతౌ మూకపర్యాయత్వేన జడశబ్దः ప్రయుక్తः. యథా నాపృష్టः కస్యచిద్ బ్రూయాత్ న చాన్యాయేన పృచ్ఛతః జానన్నపి మేధావి జడవల్లోక ఆచరేత్. నామ కశ్చిత్ పండితः సర్వాన్ విషయాన్ సుష్ఠు విజానాతి కింటు మార్గే ఏ గచ్చन्तः సంతి తాన్ ఆహూయ రే త్వయా అయం విషయः జ్ఞాయతే వా వ్యాకరణశాస్త్రే ఏవమస్తి ధర్మశాస్త్రే ఏవం రీత్యా అస్తి పురాణేషు ఏవం రీత్యా అస్తి ఇతి తు న వక్తవ్యం. కశ్చన ఆగత్య పృచ్ఛతి చేత్ తదానీమే వక్తవ్యం. నా పృష్టః కస్యచిత్ బ్రూయాత్ న చ అన్యాయేన పృచ్ఛతః. పృష్ట ఆగత్య విరుద్ధం మార్గం కంచన సమాశ్రిత్య పృచ్ఛతి చేత్ తస్మై సమాధానం నదేయం మూకవత్ ఆచరేది. జానన్నపి మేధావి జడవల్లోక ఆచరి. జడః నామ మూకः ఇత్యర్థः. మూకः యథా భవతి తద్రీత్యా ఆచరేతి. జడశబ్దాత్ గుణవచన బ్రాహ్మణాదిభ్యः కర్మణి సూత్రేణ తర శై ప్రత్యయः క్రియతే. జడాయ షకార్యకార అనుబంధలోపే జడాయ తద్ధితేష్వచామాది ఆదివృద్ధి జా యస్య సూత్రేణ అకారస్యలోపే జాడ్య శబ్దः సిద్ధ్యతే. ఇత్థం అయం గుణవాచకः అస్తి. జాడ్య శబ్దः అస్త్రీలింగశ్చ నపుంసకే అస్తి ఇది హేతుః. తస్మాత్ పంచమ్యాం జాడ్యాత్ తృతీయ భక్తో జాడ్యేన ఇది సిద్ధ్యతే. నామ జాడ్యరూప గుణహేతుక బంధన కర్మ చైత్ర ఇది బోధः. ఏవం స్థితే ధనేన కులం ఇత్యత్ర యద్యపి ధనమత్ర హేతుత్వేన ఉక్తం కింటు ధనశబ్దः ద్రవ్యవాచకः అతः ప్రకృతసూత్రేణ తత్ర పంచవిభక్తిः న ప్రవర్తతే. కుతః ఇత్యుక్తే గుణవాచకాదేవ పంచమి ఇత్యుక్తం. ధనశబ్దస్తు న గుణవాచకः కింటు ద్రవ్యవాచకः హేతోः అత్ర న పంచమి కింటు హేతౌ తృతీయ. అస్త్రియాం ఇత్యుక్తే బుద్ధ్యా ముక్తః ఇత్యత్ర యద్యపి కస్యచన పురుషస్య ముక్తౌ హేతుః బుద్ధిః అతః తృతీయ ప్రాప్నోతి కింటు విభాషాగుణే స్త్రీ సూత్రే అస్త్రియా ఇత్యుక్త్యా స్త్రీలింగే న భవతి ఇది సిద్ధాంతः. కింటు క్వచిత్ అగుణేపి దృశ్యతే క్వచిత్ స్త్రియాపి దృశ్యతే. తత్ర కథమిత్యుక్తే విభాషా ఇది యోగో విభజ్యతే తేన అగుణే స్త్రియాంచ క్వచిత్. యథా ధూమాదగ్నిమాన్. వస్తుతః ధూమశబ్దः ద్రవ్యవాచకः न तु गुणवाचकः. अथापि अस्मिन् सूत्रे विभाषयोगे विभागात् द्रव्यवाचकादपि पंचमे सिद्ध्यति. एवं नास्ति घटो अनुपलब्धेः. अनुपलब्धि नाम अत्र न उपलब्धि अनुपलब्धि. उपा इत्युपसर्गपूर्वक लब्धातोः स्त्रियां क्तिन् सूत्रेण क्तिन् प्रत्यये कृते सति उपलब्धि इति शब्दः. न अनुपलब्धि अनुपलब्धि. तावत् अयं स्त्रीलिङ्गे विद्यमानः शब्दः. वस्तुतः अनुपलब्धेः इति पंचम्या न भाव्यम् एतत् सूत्रानुसारेण. किन्तु विभाषा इति योगविभागात् स्त्रियामपि पंचमीविभक्तिः प्रवर्तते इति प्राचीनाः वदन्ति. सम्प्रति मंजूषारीत्या एवं जाड्याद्बद्ध इति बोध्यं. धूमादग्निमान् इत्यादौ ज्ञाननिष्ठजन्यजनकभावस्य विषये आरोपो बोध्यः. अतः यद्यपि धूमादग्निमान् इत्यादौ इत्युक्तं धूमादग्निमान् इति प्रयोगः. एवं
पूर्वोक्तया रीत्या नास्ति घटोनुपलब्धेः तत्र ज्ञाननिष्ठजन्यजनकभावस्य विषये आरोपः बोध्यः तेन आरोपेण अत्र पंचमी इति वक्तव्यम्। हेतुमनुष्येभ्यो निदर्श्यां रूपः इति सूत्रे हरदत्तेन विभाषा इति योगविभागः उक्तः, न तु भाष्ये। एवं स्थिते उणादयो बहुलमिति सूत्रे वार्तिकं वर्तते यथा बाहुलकं प्रकृतेस्तनुदृष्टेः। प्रकृते इति वार्तिकारैः प्रयोगः कृतः। नाम प्रकृतिशब्दः इकारः अन्त स्त्रीलिङ्गः। पंचमी कस्मिन् अर्थे पंचमी? हेत्वर्थे। केन सूत्रेण विभाषगुणस्त्रीं किन्तु अयं स्त्रीलिङ्गे वर्तते, अतः प्रकृते इति स्त्रियां या पंचमी। अतः वार्तिककार प्रयोगात् क्वचित् स्त्रीलिङ्गे पंचमी भक्तिः भवति इति वक्तव्यं, योगविभागेन पंचमी इति न वक्तव्यम्। एवं धूमादग्निमान् इत्यत्र द्रव्यवाचकोऽयं शब्दः धूमशब्दः। तस्मात् कथम् इत्युक्ते ज्ञाननिष्ठजन्यजनकभावः विषये आरोप्यते, तेन पंचमी इत्येव वक्तव्यं, योगविभागस्तु न प्रामाणिकः। चतुर्थं सूत्रं पृथग्विना नानाभिस्तृतीय अन्यतरस्याम्। अस्य सूत्रस्य लघुव्याख्यानम्। अष्टाध्याय्यां द्वितीयस्मिन् अध्याये तृतीये पादे 32 पृथग्विना नानाभिस्तृतीय अन्यतरस्याम्। पृथग्विना नानाभिः तृतीय अन्यतरस्याम् पदविभागः। अत्र द्वन्द्वसमासः। पृथक् च विना च नाना च पृथग्विना नाना इति द्वन्द्वसमासः। अपादाने पंचमी इति सूत्रात् पंचमी इति पदम् अनुवर्तते। अन्यतरस्यां नाम प्रकृतसूत्रे समुच्चयः इत्यर्थः। निपातानाम् अनेकार्थत्वात्। एवं येनपान् द्वितीय इति सूत्रात् द्वितीय इति पदं वर्तते। त्रिभिः योगे नाम पृथक् विना नाना इत्येतैः त्रिभिः योगे पंचमी विभक्तिः, द्वितीया विभक्तिः, तृतीया विभक्तिश्च भवति क्रमेण। उदाहरणं पश्यामः। पृथक् रामात् पृथक् रामं पृथक् रामेण इति। एवं विना शब्दयोगे नाना शब्दयोगे च तिस्रः विभक्तयः प्रवर्तन्ते। लघुमञ्जूषारीत्या विचारं कुर्मः। पृथक् विना नाना रामं रामात् रामेण वा। पंचम्यादीनां प्रतियोगित्वम् अर्थः। पृथक्त्वं गुणविशेषः इत्येके, भेदः इत्यन्ये, अन्त्ये इमौ भ्रातरौ पृथक् जातौ इति व्यवहारः गौणः बोध्यः। विना नाने वृते शब्द समानार्थे। पृथक् विना नाना इति त्रयोपि वर्जनार्थकाः इत्यत्र अमरकोशः प्रमाणम्। पृथग्विनान्तरेण ते हिरुङ्नाना च वर्जने। स्पष्टं पश्यन्तु। पृथक् विना अन्तरेण ऋते हिरुक् नाना इति षड् शब्दाः वर्जनार्थकाः सन्ति इति। प्रकृतसूत्रे त्रयः सन्ति। पृथक् शब्दः, विना शब्दः, नाना इति शब्दः। काशिकायां विनायोगे द्वितीया भक्तिः दर्शिता यथा विना वातं विना वर्षं विद्युत् प्रपत्रं विना विना हस्तिकृतान् दोषान् केनेमौ पातितौ द्रुमौ इति। अत्र वातं विना वर्षं विना विद्युत् प्रपत्रं विना हस्तिकृतान् दोषान् विना इमौ द्रुमौ पातितौ। इमौ वृक्षौ पातितौ। कथम् इमौ पातितौ? नाम वृक्षस्य पतने वायुः वा कारणं स्यात्, वृष्टिर्वा स्यात्, विद्युत् प्रपतनं वा स्यात्, नो चेत् हस्त्यादीनां तत्र क्रिया वा कारणं स्यात् गजादीनां। तत् किमपि नास्ति कथम् इति। अत्र सर्वत्रापि द्वितीया भक्तिः दृश्यते। विना वातं विना वर्षं विना विद्युत् प्रपतनं विना हस्तिकृतान् दोषान् इत्यां रीत्या चतुर्ष्वपि स्थलेषु विना योगे द्वितीया दृश्यते। रघुवंशे विना योगे तृतीया शशामवृष्ट्यापि विना दवाग्निः। पश्यन्तु। नाम वृष्ट्या विनापि दवाग्निः शशाम इति। एतावत् अत्र किं जातम् इत्युक्ते विनायोगे तृतीया। नानायोगे तृतीया दृश्यते यथा न नाना शम्भुना रामात्
वर्षेणाधोक्षजो नरः इति। पुनरपि वदामि, न नाना शम्भुना रामात् वर्षेणाधोक्षजो नरः। अत्र नाना शब्दयोगे तृतीय वर्तते, यथा नाना शम्भुना इति। एतत् सूत्रविहितानां द्वितीया तृतीया पञ्चमीनां प्रतियोगित्वमर्थः। नैयायिकमते पृथक्त्वम् इति कश्चन गुणः, मीमांसकमते तु पृथक्त्वं नाम भेदः भवतु। तर्हि इमौ भ्रातरौ पृथक् जातौ इति व्यवहारः वर्तते। भवता किमुक्तं पृथक् शब्दयोगे पञ्चमी इति। तर्हि इमौ भ्रातरौ इति प्रथमविभक्तिः कथम् इत्युक्ते अयं व्यवहारः तत्र गौणः अस्ति, भेदस्य आरोपात् गौणोऽयं प्रयोगः। पञ्चमं सूत्रं करणे च स्तोकाल्पकृच्छ्र कतिपयस्यासत्ववचनस्य इति। अष्टाध्याय्यां द्वितीयाध्यायस्य तृतीयस्मिन् पादे त्रयस्त्रिंशत्तममिदं सूत्रं करणे च स्तोकाल्पकृच्छ्रकतिपयस्य असत्ववचनस्य चतुष्पदं सूत्रमिदं। स्तोकाल्पसमा अत्र असत्ववचनस्य इति वर्तते। नै तत्पुरुषः सत्वस्य वचनं सत्ववचनं न सत्ववचनम् असत्ववचनं तस्य असत्ववचनस्य इति षष्ठी तत्पुरुषगर्भित नै तत्पुरुषः। अनन्तरं स्तोकश्च अल्पश्च कृच्छ्रञ्च कतिपयश्च एतेषां समाहारः स्तोकाल्पकृच्छ्रकतिपयं तस्य स्तोकाल्पकृच्छ्रकतिपयस्य इति समाहारद्वन्द्वः। अत्र अपादाने पञ्चमी इति सूत्रात् पञ्चमीत्यन वर्तते। पृथग्विना नानाभिस्तृत्यनन्तरं सूत्रात् तृतीयपदं वर्तते। अन्यतरस्याम् इति पदञ्च अत्र अनुवर्तते। पृथग्विना नानाभिस्तृत्यनन्तरस्याम् इति सूत्रात्। एवं स्थिते द्रव्यम् इत्युक्तं सत्वन्नाकु इत्युक्ते द्रव्यम् इति। कथम् इत्युक्ते द्रव्यासु व्यवसायेषु सत्वमस्त्रीतु जन्तुषु। द्रव्यम् असवः व्यवसायः जन्तुः एतेष्वर्थेषु सत्वशब्दः प्रयुज्यते। प्रकृते नाम असत्ववचनस्य नाम करणे च स्तोकाल्पकृच्छ्रकतिपयस्य सूत्रे सत्वं नाम द्रव्यम् इति। स्तोकादिभ्यः अद्रव्यवाचिभ्यः करणे तृतीय पञ्चम्यौ। द्रव्यवाचित्वे तु स्तोकेन विषयेण हतः। अत्र पश्यन्तु, स्तोकशब्दः अत्राप्यस्ति किन्तु पञ्चमेन। कुतः इत्युक्ते अत्र विद्यमानः स्तोकशब्दः द्रव्यवाचकः। स्तोकान्मुक्तः इत्यत्र यः स्तोकशब्दः स तु अद्रव्यवाचकः, प्रकृते तु द्रव्यवाचकः, अतः न पञ्चमे। एवम् अल्पेन मधुना मत्तः अत्रापि एवमेव अल्प इति शब्दः द्रव्यवाचकहेतोः नात्र पञ्चमे किन्तु तृतीयः इति। करणे इति कथनेन क्रियाविशेषणे कर्मणि द्वितीये, यथा स्तोकं पचति स्तोकशब्दः अत्र अस्ति किन्तु करणे अर्थे इति कथनेन अत्र स्तोकं पचति इत्यत्र करणार्थ न प्रतीयते किन्तु क्रियाविशेषणमिति हेतोः द्वितीया भक्तिः तत्र प्रवर्तते। इदानीं लघुमञ्जूषारीत्या सूत्रार्थः स्तोकेन स्तोकाद्वा मुक्तः। करणम् अत्र विभक्त्यर्थः। स्तोकशब्दः स्वप्रवृत्तिनिमित्त अल्पत्वपरः। शुक्लादिवत् एते धर्मपराः अपि। एवञ्च असत्ववचनता सत्वत्वञ्च सर्वनाम परामर्शयोग्यत्वं करणत्वञ्च तस्य परम्परया ईदृशार्थे एव साधुत्वं करणे च स्तोकाल्पकृच्छ्रकतिपयस्य सत्ववचनस्य इति सूत्रबलात्। तेन हि अत्र तृतीया पञ्चम्यौ एवं कृच्छ्रादियोगेऽपि इति अस्य विवरणं दीयते। मेदिनीकोशः एवं वक्ति, स्तोकस्त्रिष्वल्पे चातके पुमान्। स्तोकशब्दः अल्पार्थबोधकः वर्तते त्रिषु लिङ्गेषु। नाम स्तोकः स्तोका स्तोकं त्रिषु लिङ्गेषु वर्तते। अयं स्तोकशब्दः चातकपक्षी इत्यस्मिन्नर्थेऽपि प्रयुज्यते इति मेदिनीकोशः वदति। भवतु प्रकृते अल्पार्थे स्तोकशब्दः। कृच्छ्रशब्दः दुःखवाचकः। कतिपये नाम कति इत्यर्थः। एवं स्थित अत्र
किञ्चित् वक्तव्यमस्ति गुणे शुक्लादयः पुंसि गुणिलिङ्गास्तु तद्वति इति। नाम शुक्लादयः शब्दाः गुणवाचकाः अपि भवन्ति गुणिवाचकाश्च भवन्ति, नाम धर्मी उभयवाचकाः। यथा शुक्लादयः शब्दाः गुणवाचकाः गुणिवाचकाश्च एवं स्तोकादयः शब्दाः अत्र उक्ताः सन्ति। स्तोक अल्प कृच्छ्र कतिपय इति चत्वारः शब्दाः अपि द्रव्यवाचकाः अपि भवन्ति गुणवाचकाः। प्रकृतसूत्रे तु एते धर्मवाचकाः अर्थात् गुणवाचकाः। तस्य भावस्त्वतलौ इति सूत्रे भाष्ये उभयवचनाह्ये द्रव्यञ्चाहुर्गुणञ्च इति स्पष्टमुक्तम्। एते उभयवचनाः भवन्ति, द्रव्यञ्च आहुः गुणञ्च, द्रव्यवाचकाः अपि भवन्ति गुणवाचकाः। प्रकृतसूत्रे तु एतेषाम् अद्रव्यवाचित अर्थात् गुणवाचित्वम् इति। एवं स्थिते वैयाकरणानां स्वीयम् एकं द्रव्यं वर्तते। नैयायिकास्तु गुणाश्रयः द्रव्यं क्रियाश्रयः द्रव्यं तद् अस्माभिः स्वीक्रियते नास्ति शङ्का, किन्तु क्वचित् अस्मदीय व्याकरणशास्त्रसम्बन्धप्रक्रिया निर्वहणार्थं किञ्चित् द्रव्यलक्षणमेकमुक्तं। कथं? वस्तूपलक्षणं यत्र सर्वनाम प्रयुज्यते द्रव्यमित्युच्यते सोऽर्थो भेदत्वेन विवक्षितः इति। सर्वनामपरामर्शयोग्यं द्रव्यं, द्रव्यद्वारा अत्र गुणस्य करणत्वं। साक्षात् गुणस्य करणत्वं कुत्रापि न भवति, किन्तु द्रव्यद्वारा अत्र उदाहरणेषु करणत्वं भवति। षष्ठं सूत्रं दूरान्तिकार्थेभ्यो द्वितीया च इति। अष्टाध्याय्यां द्वितीयस्मिन् अध्याये तृतीये पादे 35तममिदं सूत्रं दूरान्तिकार्थेभ्यो द्वितीया च इति। दूरान्तिकार्थेभ्यः द्वितीया च त्रिपदं सूत्रमिदम्। अपादाने पञ्चमी इत्यस्मात् पञ्चमी इत्यन वर्तते। पृथग्विना नानाभिस्तृतेन सूत्रात् तृतीय पदं वर्तते। इदानीं दूरञ्च अन्तिकञ्च दूरान्तिके, दूरान्तिके अर्थौ येषां ते दूरान्तिकार्थाः तेभ्यः दूरान्तिकार्थेभ्यः इति विग्रहः। एतावता द्वन्द्वगर्भित बहुव्रीहि समासोऽयं। दूरान्तिकार्थेभ्यः द्वितीया चात् पञ्चमी तृतीये। अत्र प्रातिपदिकार्थे इमाः भवन्ति, नाम द्वितीया विभक्तिः, पञ्चमी विभक्तिः, तृतीया विभक्तिश्च प्रकृतसूत्रेण धीयमानाः तिस्रः विभक्तयः प्रातिपदिकार्थे भवन्ति। यथा ग्रामस्य दूरं, ग्रामस्य दूरात्, ग्रामस्य दूरेण। एवमेव ग्रामस्य अन्तिकम्, अन्तिकात्, अन्तिक इत्येवं रीत्या तत्र भवति इति। असत्त्ववचनस्य इत्यनेन सत्त्ववचने तु नाम द्रव्यवाचित्वे तु इदं सूत्रं न प्रवर्तते। अतः दूरः पन्थाः इत्येव तत्र भवति। न द्वितीया, न पञ्चमी, नापि तृतीया। लघुमञ्जूषायां ग्रामस्य दूरात् दूरेण दूरं वा गतम्, अत्र पञ्चम्यादयः प्रातिपदिकार्थे। दूरदेशवृत्तिः दूरशब्दार्थः, षष्ठ्यर्थः सम्बन्धः, ग्रामसम्बन्धि दूरदेशवृत्तिगमनम् इत्यर्थः। एतेन ग्रामस्य अन्तिकात् इति व्याख्यातं। समीपदेशवृत्तिः अन्तिकार्थः। आशयः स्पष्टतया वर्तते। नाम इतः पूर्वं यानि उदाहरणानि तान्येव अत्रापि प्रस्तुतानि। एतावता अस्मिन् पाठे विचारिताः अंशाः सन्ति। प्रतिनिधिप्रतिदाने च यस्मात् अकर्तर्युरिणे पञ्चमे विभाषा गुणे स्त्रियां पृथग्विना नानाभिस्तृति अनितरस्यां करणे च स्तोकाल्पकृच्छ्रकतिपयस्य सत्त्ववचनस्य दूरान्तिकार्थेभ्यो द्वितीये षण्णां सूत्राणां लघु व्याख्यानं कृतम्। अनन्तरं मञ्जूषारीत्या एतेषां सर्वेषां विचारः कृतः। एतावता सुबर्थविचारे पञ्चमी विभक्त्यर्थसम्बद्धाः सर्वेऽपि पाठाः 15 पाठाः समाप्ताः। इतः परं षष्ठ्यर्थविचारः आरप्स्यते इति शम्।